श्रीनारायणीयम् सप्ताशीतितमदशकम् कुचेलोपाख्यानम् कुचेलनामा भवतः सतीर्थ्यताम् गतस्स सान्दीपने मन्दिरे द्विजः त्वदेकरागेण धनादीनि स्पृहो दिनानि निन्ये प्रशमे गृहाश्रमे समानशीलापि तदीयवल्लभा तथैव नोचित्त जयं समेयुषि कदाचिदोचे भतवृत्तिलब्धये रमापति किं न सका निषेव्यते इति ऋतोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकन कौतुकाद्ययो वहन् पठान्ते पृथुकाणुपायनम् गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैभ्या भवनं समेयिवान् प्रवेश्य वैकुण्ठमिवाप निर्वृतिम् तवातिसम्भावनयातु किं पुनः प्रपूजितं तं प्रियया च वेजितं करे गृहे त्वा कथय पुराकृतं यदिन्धनार्थं गुरुदारचोदितैरपर्तुवर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं फलाधत प्रगृह्यमुष्टौ सकृदाशिते त्वया कृतं कृतं नन्वियते ते सम्भ्रमात् रमा किलोपेत्य करं रुरोधते भक्तेषु भक्तेन स मानितस्त्वया पुरीं वसन्नेकनिशा महासुखम् बता परेत्योर्द्रविणं विनाययो विचित्ररूपस्तव कल्वनुग्रहः यदि ह्ययाचिष्य मदास्य दच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक् लीलास्मितमग्नधी पुनः क्रमादपश्यन् मणिदीप्रमालयम् किं मार्गविभ्रंश इति भ्रमन् क्षणम् गृहं प्रविष्ट स ददर्श वल्लभां सखी परीता मणिहेमभूषिता बबोध चत्वत्करुणामाद्भुताम् सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्ति भरो मृतं ययो त्वमेव मापूरित भक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गदान् इति कुचेलोपाख्यानं सप्ताशीतितमदशकं समाप्तम्।